श्री श्री श्रीनवनारसिंहमङ्गलश्लोका श्रीपराङ्गुशयोगीन्दरसटारिप्रमुखान् गुरून् मङ्गलाशासनापरान्महिताननि सम्भजे जगज्जन्मादिलीलाय चक्षूर्निवासाय जगच्चक्षुर्निवासाय नरसिंहाय मङ्गलम् नव नरसिंहमूर्तय ज्वालाहो बलमालोल क्रोडकारण्य भार्गवाह योगानन्दच्छत्रवट पावनानवमूर्तयः ज्वाला नरसिंह हिरण्यस्तम्भ सम्भूति प्रख्यात परमात्मने प्रह्लादाति मूषे ज्वाला नरसिंहाय मङ्गलम् अहो बलनरसिंह श्रीषडारि यतीन्द्रातियोगि हृत्पद्मभानवे सर्वत्र परिपूर्णायाहोबिलेशाय मङ्गलम् मालोल नरसिंह वारिजावारितभैर्वाणिपतिमुखैक्षुरैः महिताय महोदारमालोलायस्तु मङ्गलम् क्रोढनरसिंह वराहकुण्डे मेदिन्यैवाराहातप्रदायिने दन्तलग्नहिरण्योक्षदंष्टसिंहाय मङ्गलम् कारज्ञ नरसिंह गोभूहिरण्यनिर्विण्ण गोपीलज्ञानधायिने प्रभञ्जनसूनासीरकार ज्ञायास्तु मङ्गलम् भार्गव नरसिंह भार्गवाक्य तपस्वी स भावनाभावितात्मने अक्षयति ततीरथ भार्गवायास्तु मङ्गलम् योगानन्द नरसिंह चतुरान चेदोब्ज चित्र वेदातृग्वरस्ताय योगानन्दाय मङ्गलम् छत्रवट नरसिंह हा हा हु क्वाक्य कृतात्मने मङ्गलम् पावन नरसिंह भारद्वाज महायोगी महापातक तापनीयरःस्यात् पावनाय तु मङ्गलम् मङ्गलाशासनमिदं वा निवासमुनीरितं महनीयं पटन् शृण्वन् मङ्गलायतनं भवेत् इति श्रीनवनरसिंहमङ्गलश्लोका सम्पूर्णम्